नियतिकृतनियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। गते दिने पर्यायोक्तालंकारस्य विचारः जातः। तत्र अवलोकितं यत् विवक्षितस्य अर्थस्य प्रकारान्तरेण व्यञ्जनया प्रतिपादनं पर्यायोक्तं वर्तते। एकः एव पदार्थः तत्र व्यङ्ग्यः भवति, वाच्यश्च भवति, किन्तु वाच्यदशायां व्यङ्ग्यदशायां च प्रकारतायाः विशेष्यतायाश्च भेदः भवति। पर्यायोक्तस्य अलङ्कारस्य अन्यानि अपि विविधानि उदाहरणानि द्रष्टुं शक्यन्ते। यथा वक्तव्यं वर्तते, अहं कञ्चित् कथयामि, भवद्भिः अत्र आगन्तव्यम्। कञ्चन महापुरुषम् अहं वदामि, भवद्भिः अत्र आगन्तव्यम्। अत्र आगमनस्य प्रार्थना विवक्षितः अर्थः वर्तते, किन्तु अयम् अर्थः साक्षात् नोक्त्वा प्रकारान्तरेण यदा प्रतिपाद्यते तदा पर्यायोक्तं भवति। यथा भवद्भिः अत्र आगन्तव्यम् इति न कथयित्वा एवं उच्यते, अयं देशः भवता अलंकरणीयः। तो अयं देशः भवता अलंकरणीयः इति शब्देन आगमन प्रार्थना रूपः एव अर्थः व्यञ्जनया प्रतिपाद्यते। अयं देशः भवता पवित्रीकर्तव्यः, अथवा अहं सफलजन्मा कर्तव्यः, अहं पुण्यवान् विधातव्यः इह भवता, अर्थात भवता आगन्तव्यम्। अस्य देशस्य भाग्यानि भवता उज्जीवनीयानि। एवं आगमन प्रार्थना रूपः एव अर्थः प्रकारान्तरेण, चमत्कारिणा प्रकारान्तरेण प्रतिपाद्यते। कञ्चित् पृच्छति, भवतः किं नाम? तो नाम पृच्छा, नाम प्रश्नः
वक्तव्यः भवति, किन्तु नाम एव प्रकारान्तरेण उच्यते। भवतः अभिधाने कानि कानि पुण्यवन्ती अक्षराणि समायान्ति। एतद् वाक्यश्रवणेन श्रोतरि आनन्दः जायते। स विचारयति यत् अयं मां कथयितुम् इच्छति यत् अहं पुण्यातिशयवान् अस्मि, अतएव तु मम नाम्नि यानि अक्षराणि आगच्छन्ति तानि पुण्यवन्ती अनेन उक्तानि। एवं चमत्कारिणा प्रकारान्तरेण विवक्षितस्य अर्थस्य प्रतिपादनं पर्यायोक्तं वर्तते। पर्यायेन भङ्ग्यन्तरेण प्रकारान्तरेण प्रतिपादनं तत्रापि चमत्कारिणा प्रकारेण। अतएव अलंकारत्वं सिद्ध्यति। अत्र व्यङ्ग्यापेक्षया वाच्यस्य एव चमत्कारिता भवति। भवतः नाम्नि कानि पुण्यवन्ती अक्षराणि आगच्छन्ति इति वाक्यार्थज्ञानेन श्रोतरि कश्चन आनन्दः चमत्कारः अनुभूयते। भवतः नाम किम् इति विवक्षितः यः व्यङ्ग्यार्थः वर्तते प्रस्तुत वाक्यार्थस्य, तस्य कथने तथा चमत्कारः नानुभूयते। एवं पर्यायोक्तालंकारे व्यङ्ग्यार्थस्तु भवति, विवक्षितः अर्थः व्यङ्ग्यः भवति, व्यञ्जना व्यापारे न प्रतिपाद्यते। किन्तु व्यङ्ग्यार्थः चमत्कारी न भवति, तस्मात् कारणात् पर्यायोक्तम् अलंकारः वर्तते। अत्र वाच्ये एव चमत्कारः व्यङ्ग्यापेक्षया। अतः अत्र चित्रकाव्यत्वं स्वीक्रियते। अत्र पर्यायोक्ते ध्वनेः अंतर्भावः न भवति इति ध्वनि सिद्धान्तस्य सारं प्रतिपादितं वर्तते। अयम् अलंकारः गतदिने एव प्रतिपादितः स्मारणार्थं पुनरत्र उक्तम्। अद्य अवसरः वर्तते काव्यप्रकाशे दशमोल्लासे अग्रे विद्यमानस्य उदात्तालंकारस्य। तत्र उदात्तस्य द्विविधं लक्षणम् अत्र प्रतिपादितम् अस्ति। उदात्तालंकारः द्विविधः भवति। तत्र प्रथमः यः उदात्तालंकारः तस्य लक्षणं वर्तते उदात्तं वस्तुनः संपत्। उदात्तम् उद उपसर्गः
आंग उपसर्गः दा धातोः अत्र कर्मणि क्त प्रत्ययः वर्तते। उत्कृष्टतया उत्कर्षेण आदानस्य कर्म इति अर्थः योगार्थः भवति। उद उपसर्गः आंग उपसर्गः दा धातुः अत्र दा धातोः त आदेशः भवति। यतो हि आंग इति अजन्तः उपसर्गः वर्तते, अतः अच उपसर्गात्तः इति सूत्रेण त आदेशः तो उदात्तम्। उत्कर्षेण आदीयते गृह्यते इति उदात्तम्। उदात्तम् अत्र योगार्थः अस्ति। अस्मिन् अलङ्कारे सम्पदः आदीयन्ते। सम्पत् या वर्तते सा सम्पत् आदानस्य कर्म भवति। तो वस्तुनः सम्पत् इति लक्षणं वर्तते। उदात्तम् इति लक्ष्यम् अस्ति। तो वस्तुनः अत्र कस्यचित् पदार्थस्य या सम्पत् वर्तते, धन शौर्यादि रूपः, धन शौर्यादि रूपा या अस्ति सम्पत्, तस्याः सम्पदः योगः यत्र वर्ण्यते। कस्मिंश्चित् पदार्थे सम्पदः योगः अत्र वर्ण्यते। सम्पदः कविना योगः अत्र वर्ण्यते। अस्मिन् सूत्रे उदात्तं वस्तुनः सम्पत् इत्यनन्तरं वर्ण्यते इति क्रियापदम् अनुवर्तते, अध्याह्रियते। तर्हि वस्तुनः वर्ण्यमाना सम्पद उदात्तम् उच्यते। कस्यचित् पदार्थस्य धन शौर्यादि यत् वर्ण्यमानं भवति तत् उदात्तम् अस्ति। कस्मिंश्चित् पदार्थे सम्पदः योगः सम्बन्धः यत्र प्रतिपाद्यते, यथा अत्र उक्तं सम्पत् समृद्धि योगः। कारिकायां प्रयुक्तेन सम्पत्पदेन समृद्धि योगः विवक्षितः। सम्यक् रिद्धिः समृद्धिः वर्तते। रिध वृद्धौ धातुः ततः क्तिन् प्रत्ययः। तर्हि समृद्धिः सम्पत् यत् वर्तते, रिद्धेः आधिक्यं यत् वर्तते, तो समृद्धेः योगः सम्पदः धन शौर्यादेः योगः यः वर्तते, सम्बन्धः वर्ण्यमानः, स उदात्तालङ्कारः उच्यते।
तत्र कवि प्रतिभा गोचरत्वम अलंकार प्रस्तावात् समायातम एव अनुवर्तते एव तेन चमत्कारी वस्तु समृद्धि योगः वर्ण्यमानः चमत्कारी वस्तु समृद्धि योगः पदार्थ समृद्धि योगः उदात्तम उच्यते इति प्रथमः यः उदात्तालंकारः तस्य लक्षणं यत्र कृतं तस्य उदाहरणं दीयते। मुक्ताः केलि विसूत्रहारगलिताः सम्मार्जनीभिर्हृताः प्रातः प्रांगणसीम्नि मंथरचलत् बालांघ्रि लाक्षारुणाः दूराद्दाडिम बीजशंकितधियः कर्षन्ति केलीसुकाः यद्विद्वद्भवनेषु भोजनृपतेः तत् त्यागलीलायितम्। अत्र भोजराजस्य विद्वत्प्रियत्वं दानशौण्डत्वं च वर्ण्यते। भोजराजः विदुषां प्रियः राजा, किंच विद्वद्भ्यः सर्वस्वं दातुं समुद्यतः आसीत्। विदुषी दानशौण्डता तस्य प्रसिद्धा वर्तते। अतः अत्र तस्यैव भोजस्य दानशीलतायाः अतिशयः प्रतिपाद्यते। अत्र उच्यते यत् विद्वद्भवनेषु विदुषां भोज राजस्य राज्ये वर्तमानानां भोजराजं समाश्रितानां विदुषां भवनेषु किं भवति? केलीसुकाः, केली प्रयोजनाः ये सुकाः सन्ति, क्रीडार्थं पालिताः ये शुकाः सन्ति, कीराः सन्ति, ते शुकाः कर्षन्ति, ते शुकाः कर्षन्ति। किं कर्षन्ति? तर्हि आकर्षन्ति, तर्हि उच्यते मुक्ताः। मौक्तिकानि, तो मुक्ताः ये सन्ति, याः सन्ति, मौक्तिकानि यानि सन्ति, तानि कीदृशानि सन्ति? तर्हि उच्यते केलिविसूत्रहारगलिताः। विद्वांसः रात्रौ स्वस्वप्रियतमाभिः केलिं कुर्वन्ति, संभोगक्रीडां कुर्वन्ति। तत्र आलिंगनादि क्रमेण तेषां विदुषां प्रियतमानां गले स्थिताः ये हाराः भवन्ति, मौक्तिकहाराः ये भवन्ति, ते
सूत्ररहिता भवन्ति त्रुट्यन्ति। एवं सूत्रस्य भंगात् हारे ग्रथिताः याः मुक्ताः सन्ति ताः निपतन्ति तेषां विदुषां केलिगृहे। अतः उक्तं केलिविसूत्रहार गलिताः मुक्ताः ते केलिशुकाः कर्षन्ति। केलिषु संभोग क्रीडासु विसूत्राः ये हाराः। विगतं सूत्रं विगतः तन्तुः यस्मात् येभ्यः ते विसूत्राः ये सूत्ररहिताः छिन्नसूत्राः ये हाराः सन्ति तेभ्यः हारेभ्यः गलिताः पतिताः याः मुक्ताः सन्ति यानि मौक्तिकानि सन्ति तानि केलिशुकाः कर्षन्ति। ये शुकाः विद्वद्भवनेषु क्रीडार्थं पालिताः सन्ति। पुनः ते ताः मुक्ताः कीदृशः सन्ति तर्हि उच्यते सम्मार्जनीभिः हृताः। सम्मार्जनी शोधनी उच्यते, हिंदी भाषायां झाड़ू इति उच्यते। तो सम्मार्जनीभिः ताः मुक्ताः हृताः भवन्ति आहृताः भवन्ति एकत्र स्थापिताः भवन्ति। प्रातः काले या दासी वर्तते सा सम्मार्जनीभिः विदुषां केलिभवनं शोधयति। दास्यः सम्मृजन्ति। अतः सम्मार्जनीभिः ताः मुक्ताः प्रातः काले प्रांगणसीम्नि भवनस्य भवनानां वा यानि प्रांगणानि सन्ति ये चत्वराः सन्ति अजिराः सन्ति प्रांगणस्य सीम्नि अंगनस्य प्रान्ते सम्मार्जनीभिः याः मुक्ताः हृताः भवन्ति। हृताः एकत्र कृताः सन्ति। किंच दासीनां सम्मार्जनीभिः शोधयित्रीणाम् आगमनात् प्राक् तत्र नानाबालाः मन्दमन्दं तत्र चरन्ति। तो बालाः अत्र बाला शब्दः 16 वर्षाः नायिकाः इति व्याख्यान्ति। तब बालानां तासां नायिकानां चरणेषु लाक्षारसः वर्तते। अतः लाक्षारसस्य संपर्कात् ताः मुक्ताः अरुणाः भवन्ति रक्तवर्णाः भवन्ति। बालाः प्रभातकाले प्रांगणे चलन्ति। तासां बालानां चरणयोः यः लाक्षारसः महावररसः वर्तते तस्य संपर्केण निर्मलाः अपि श्वेताः अपि मुक्ताः तत्र अरुणाः भवन्ति। बालाः अपि
न अश्ववत धावन्ति अपितु मंथरम चलन्ति मंदम चलन्ति अनेन बालानां नितंबिनित्वं प्राशस्त्यम गजगामिनीत्वं बालानाम् अत्र द्योत्यते। तो मंथरम मंदम मंदम चलन्त्यः याः मंदम मंदम नितंब भारवशात् स्वभाववशात् वा चलन्त्यः याः बालाः सन्ति तासां बालानाम् अंघ्रयः चरणाः ये सन्ति तेषाम् अंघ्रीणां चरणानां यः वर्तते लाक्षारसः तेन अरुणाः मुक्ताः भवन्ति पुनश्च ताः पश्चात् दासीभिः सम्मार्जनीभिः प्रातः काले प्रांगणस्य सीम्नि हृताः भवन्ति एकत्रिताः भवन्ति। तो एतादृश्यः याः मुक्ताः सन्ति ताः मुक्ताः प्रातः काले केलिशुकाः कर्षन्ति स्वचंचुभ्यां भक्षणार्थं गृह्णन्ति। कथम? तो केलिशुकेषु भ्रांति जाता यत एते पदार्थाः मुक्ताः न सन्ति अपितु दाडिम बीजानि सन्ति। तर्हि दाडिम बीजस्य भ्रमेण ताः मुक्ताः कर्षन्ति एते केलिशुकाः। एवं केलिशुकेषु मुक्तासु दाडिम बीज भ्रमः अत्र प्रतिपादितः भवति। सभ्रमः कवि प्रतिभागोचरः अतः भ्रांतिमान् अपि यत्र अलंकारः वर्तते। तत्र मुक्तानाम् आकारः दाडिम बीजवत् भवति। तत्र लाक्षारस संपर्केण रक्तगुणः अपि तत्र आयातः। एवं रक्तानि यानि मौक्तिकानि सन्ति तेषु दाडिम बीजस्य भ्रमेण ताः मुक्ताः केलिशुकाः अत्तुम कर्षन्ति। दाडिम बीज संकित धियः। तो दूरात् दाडिम बीजस्य दाडिम बीज संकित धियः दाडिम बीज संकिता वर्तते धीः बुद्धिः येषां ते दाडिम बीजेषु दाडिम बीज विषये संकिता वर्तते संकावती वर्तते धीः बुद्धिः येषां ते। अत्र संकित शब्दः यद्यपि संदेहस्य बोधकः किंतु संकित संबंधेन संकित शब्देन अत्र लक्षणया भ्रांता इति भ्रमरूपः अर्थः ग्रहणीयः। यतो हि यत्र संशयः भवति शंका भवति तत्र प्रवृत्तिः न भवति। यावत् रज्जौ संदेहः भवति अयं
रज्जु वर्तते अथवा सर्पः तावत् तत्र प्रायेण न प्रवृत्तिः भवति न निवृत्तिः भवति, किन्तु यदा तत्र रज्जौ सर्पत्वेन निश्चयः भवति तदा कार्यं सम्पद्यते, अर्थक्रियाकारिता तत्र आगच्छति। यत् अरे सर्पः अस्ति, दण्डः आनीयताम्, अयं मां दंशति इत्यादि। अतः दूरत्वेन कारणात् दाडिम बीज विषयेषु शंकिता वर्तते, भ्रांता वर्तते। धीः बुद्धिः येषां ते केलिशुकाः कर्षन्ति, तत्कर्षणे प्रवृत्तिः या वर्तते, अनया प्रवृत्त्या भ्रांतिः एव अत्र सुखेषु अनुमीयते। दाडिमाकार मौक्तिकेषु प्रवृत्तिः या वर्तते तस्याः प्रवृत्तेः जनिका भ्रांतिः अत्र अस्ति। तो विद्वद्भवनेषु यत् केलिशुकाः कर्षन्ति, विदुषां भवनेषु केलिशुकाः केलिविसूत्रहार गलिताः प्रातः सम्मार्जनीभिः हृताः मंथरचलद बालांघ्रिलाक्षारुणाः प्रांगणसीम्नि प्रातः सम्मार्जनीभिः हृताः मुक्ताः दूरात् दाडिम बीज संकित धियः सन्तः यत् कर्षन्ति। तो यत् इति कर्षण क्रियायाः विशेषणं वर्तते। केलिशुक कर्तृकं यत् वर्तते दाडिम बीज भ्रम प्रयुक्तं मुक्ता कर्मकं कर्षणं। तत्कर्षणं किम अस्ति? तत्कर्षणं वस्तुतः भोजनृपतेः त्यागलीलायितं। भोजनृपतेः त्यागरूपाया वर्तते लीला क्रीडा, तो त्यागलीला इव आचरितं त्यागलीलायितं। त्यागरूपाया दानरूपाया लीला क्रीडा वर्तते भोजनृपतेः, तस्याः एव आचरणं वर्तते, अर्थात त्याग लीला वत वर्तते कर्षणम् एतत्। त्याग लीलायितं वर्तते। अत्र प्रतीयते यत् भोजेन एतावत् दत्तं येन महार्घमुक्तानां विविधाः हाराः विद्वद्भिः स्वपत्नीनां कृते निर्मिताः। तत्र याः मुक्ताः छिन्नसूत्रेभ्यः हारेभ्यः पतन्ति, ताः मुक्ताः पुनः न आदीयन्ते, एताः मुक्ताः उच्छिष्टाः याताः। अतः भुक्तानां मौक्तिकानां पुनः भोगः न कर्तव्यः, अन्याभिः मुक्ताभिः पुनः नवाः हाराः निर्मातव्याः इति धिया ताः मुक्ताः सम्मार्जनीभिः आह्रियन्ते। अन्यत्र धूलिकणवत् प्रांगणसीम्नि तत्र स्थाप्यन्ते। एतेन मुक्तानां प्राचुर्यं विद्वत्सु समृद्धि योगः अत्र प्रतीयते। एवं विद्वद्भवनेषु समृद्धि योगः अत्र वर्णितः।
अतः अत्र उदात्तनामकः प्रथमः अलङ्कारः वर्तते। अत्र समृद्धेः योगः वस्तुतः अस्ति। समृद्धेः अतिशयः अत्र अतिशयोक्तिः अलङ्कारः अत्र नास्ति वस्तुतः। अतिशयोक्तिः तत्र भवति यत्र स पदार्थः न भवति किन्तु कल्प्यते। यथा मुखं चन्द्रः नास्ति किन्तु तत्र चन्द्रत्वम् आरोपितं भवति। चन्द्रत्वम् आरोप्य मुखमेव उच्यते चन्द्रः। भवनप्रासादे चन्द्राः विचरन्ति। अत्र तु समृद्धेः योगः अस्ति। वस्तुतः समृद्धिमन्तः सन्ति भोजाश्रिताः विद्वांसः। अतः अतिशयोक्तेः अत्र तथा संभावना न कर्तव्या। कुवलयानन्दे एतादृशे स्थले अत्युक्तिनामकः अलङ्कारः स्वीकृतः, किन्तु अयम् अत्युक्तिनामालङ्कारः पृथक्त्वेन न स्वीकरणीयः। अयम् अलङ्कारः उदात्तालङ्कारे एव मम्मटमतेन अन्तर्भवति। एवं विदुषां समृद्धियोगः वर्तते। यदि एतादृशः समृद्धियोगः वर्तते तर्हि राज्ञः भोजस्य समीपे या भोजेन सह कियान् समृद्धियोगः आसीत्, कियद्धनं तत्र आसीत् इति कः वर्णयितुं शक्नोति। एवं विद्वत्सु तु समृद्धियोगः वर्णितः, किन्तु व्यञ्जनया यत्र वर्णनीये भोजरूपे राजनि समृद्धेः अतिशयः व्यञ्जनावृत्त्या प्रतिपाद्यते। एवं प्रथमः उदात्तालङ्कारः अयम् अस्ति। द्वितीयस्य उदात्तालङ्कारस्य लक्षणम् उच्यते महतां चोपलक्षणम्। अत्र उक्तं महतां ये महान्तः सन्ति, महापुरुषाः उदारचरिताः अथवा महान् यः वर्तते पदार्थः, तेषां महतां पदार्थानां वर्णनीयं पदार्थं प्रति यत् उपलक्षणं वर्तते, अंगभावः वर्तते, अंगता वर्तते, सा अंगतायपि उदात्तालङ्कारः एव भवति। तो महताम् उपलक्षणं च उदात्तम्। तो महताम् अंगभावः वर्ण्यते इति पदम् अत्रापि योजनीयम्। च इति पदेन उदात्तम् इति ग्राह्यम्। तर्हि उपलक्षण शब्दः यः वर्तते तस्य अंगत्वरूपः अर्थः करणीयः। तर्हि द्वितीयस्य उदात्तालङ्कारस्य लक्षणं पर्यवस्यति वर्ण्यमाना महतां पदार्थानां वर्णनीयं पदार्थं प्रति अंगता उदात्तं वर्तते। अतएव उच्यते उपलक्षणं
अंगभावः उपलक्षण शब्देन अंगभावः अंगता अत्र विवक्षिता। कुत्र अंगता तर्हि उच्यते यह उपलक्षणीयः अर्थः वर्तते, अर्थात उपकरणीयः महच्चरित्र वर्णनेन ज्ञापनीयः उपलक्षणीयः यः वर्तते अर्थः तस्मिन् उपलक्षणीये अर्थे अंगता एवं वर्ण्यमाना महतां पदार्थानां वर्णनीयम् उपलक्षणीयम् अर्थं प्रति अंगता उदात्तं वर्तते। उदाहरणं दीयते तत्र अरण्यस्य दण्डकारण्यस्य वर्णनं प्रस्तुतम् अस्ति। इदं वर्तते दण्डकारण्यम्। अत्र पुष्पक विमाने स्थितः यः वर्तते लक्ष्मणः, तस्य अंगदं प्रति उक्तिः अस्ति। अंगदं प्रति लक्ष्मणः कथयति कि इदं तत् अरण्यम् अस्ति, इदं प्रत्यक्षीक्रियमाणं तत् पूर्वानुभूतम् अर्थात प्रत्यभिज्ञायाः विषयः यः वर्तते इदं वनम्, तो इदं तत् वनम् अस्ति। हे अंगद, इदं तदेव अरण्यं दण्डकारण्यं वर्तते यस्मिन् रामः रक्षःक्षयं चकार, रक्षसां क्षयं विनाशं चकार कृतवान् किल। कीदृशः रामः, यः महान् पितुः वचनं पालयन् नाना दुःखानि अनुभूतवान्। तो दशरथ वचनानुपालन व्यसनी, दशरथस्य स्वपितुः यत् वचनं वर्तते, या आज्ञा तस्याः अनुपालनं यत् वर्तते तत् अनुपालनम् अनेन रामेण अनिच्छया न कृतम्, अपितु दशरथ वचन पालनम् अस्य व्यसनम् एव वर्तते। यथा कस्यचित् सुरापानस्य व्यसनं, कस्यचित् अध्ययनस्य व्यसनं, अध्ययनं विना स्थातुं स न शक्नोति, एवं च सुरापानं विना न स्थातुं शक्नोति, तथैव दशरथ वचनानुपालनं विना रामः न स्थातुं शक्नोति। रामे यत् रामत्वं वर्तते तत्र रामत्वस्य कारणं वर्तते दशरथ वचनानुपालनम्। तर्हि दशरथस्य वचनस्य अनुपालनम् एव अनुपालनं वर्तते व्यसनम्। तो दशरथ वचनानुपालन व्यसनी, अत्र दशरथ वचनानुपालनं व्यसनं यस्य सः दशरथ वचनानुपालन व्यसनः इति बहुव्रीहि समासेनैव अत्र अर्थस्य संगति भवति। अतः पुनः अत्र इनि प्रत्ययः कृतः वर्तते। तो दशरथ वचनानुपालन व्यसनी यत्र विग्रहः कर्तव्यः, दशरथ वचनानुपालनम् एव वर्तते व्यसनम्। मयूरविंशकादिः समासः तद् व्यसनम् अस्ति अस्य इति तद् व्यसनी।
अत्र प्रश्नः भवति, यदि बहुव्रीहिणैव मत्वर्थस्य लाभः भवति तर्हि यत्र व्यसनी इति पुनः यः मत्वर्थः इनि प्रत्ययः कृतः वर्तते तस्य किं प्रयोजनं? तर्हि एवं वक्तुं शक्यते, इनि प्रत्ययः यत्र नित्यतां द्योतयति, दशरथ वचनानुपालन रूपं व्यसनं भगवती रामे नित्यं वर्तते। अतः दशरथ वचनानुपालन व्यसनेन नित्य संबद्धः, तेन व्यसनेनैव स प्रशस्तः यः जातः सः एवं इनि प्रत्ययः अत्र प्रशंसार्थे एवं च नित्यार्थे स्वीकरणीयः। एतादृशः रामः अत्र रक्षः क्षयं चकार। पुनः कीदृशः रामः? तो निवसन्, तो यस्मिन् दण्डकारण्ये वासं कुर्वन्। कीदृशः रामः? बाहुसहायः। बाहुः एव केवलः भुजः एव वर्तते सहायः सहायकः यस्य सः रामः। यद्यपि यत्र एव शब्दः न प्रयुक्तः तथापि एकः अभक्षः न्यायः भवति। अयम् अभक्षः वर्तते, अयं पयोव्रतः वर्तते, ते इत्यादौ भवति अपः एव भक्षयति, पयः एव व्रतयति। तत्र समासे एवकाराभावेपि तत्र अवधारणरूपः अर्थः गृह्यते। तथैव अत्र बाहुः एव वर्तते, केवलः भुजः एव वर्तते सहायः यस्य सः, न तु अन्यः कश्चन पुरुषः सहायः, अन्ये वा सहायाः यस्य। एतादृशः महावीरः यः रामः, यः दशरथ वचनानुपालनेन पालनव्यसनवान् वर्तते, महान् पितृभक्तः स रामः अत्र रक्षः वधं चकार। तो यत्र रक्षसां वधं चकार तदेव इदम् अरण्यम् अस्ति, तदेव इदं वनं वर्तते। अत्र दण्डकारण्यं यत् वर्तते तदेव निर्दिश्यमानं वर्तते, वर्णनीयं वर्तते लक्ष्मणेन अंगदं प्रति। यतो हि पुष्पक विमानात् दृश्यमानम् इदमेव वनम् अस्ति, तो वर्णनीयता वर्तते दण्डकारण्यस्य। तत्र दण्डकारण्यस्य उत्कर्षः प्रतिपादनीयः अत्र भवति। तो कस्मिंश्चित् पदार्थे कस्मिंश्चित् पुरुषे उत्कर्षः महापुरुषाणां उत्कृष्ट पदार्थानां वा संसर्गात् भवति इति लोकव्यवहारेपि प्रसिद्धं कि यस्य महद्भिः नेत्रिभिः उत्कर्षः सम्बन्धः भवति तेन सोऽपि उत्कृष्टः मन्यते, ततः सर्वे बिभ्यति। अतः एव तु केचन इदानीं मिथ्यापि प्रतिपादयन्ति यत् तेन सह महता नेत्रा सह मामकीनः परिचयः, येन अन्ये ये स्वल्पबुद्धयः ते बिभ्यतु इत्यादि। तो अत्र महापुरुषस्य रामस्य निवासात् यः वर्तते संबंधः, तो महापुरुष निवासेन दण्डकारण्यस्य यत्र उत्कर्षः प्रतिपादितः। एवं महतः रामस्य यत् वर्तते तच्चरितं यत् कर्म वर्तते तत्कर्म महापुरुषचरितं दण्डकारण्यस्य उत्कर्षकत्वात्
अंगम अस्ति यत् उत्कर्षकं भवति, यत् कारणं भवति तद् भवति अंगम। यत् उत्कृष्टं भवति, यत् उपकृतं भवति तत् उपकृतम् एव भवति अंगी। तो उपकारकस्य तत्र अंगता भवति। एवं यत्र महापुरुषस्य कञ्चित् वर्णनीयं पदार्थं प्रति अंगता प्रतिपाद्यते तत्रापि उदात्तालंकारः भवति। अत्र पुनः एकः प्रश्नः समुत्थाप्यते यत् अत्र भगवती रामे उत्साहः प्रतीयते। बाहुमात्र सहायेन रामेण 14,000 परिमितानां रक्षसां वधः अत्र कृतः। अतः अयं महावीरः महाशूरः। अतः अत्र रामे उत्साहरूपः स्थायी भावः व्यज्यते। अतः वीररसः यत्र भवतु अत्र उदात्तालंकारः कथं स्वीक्रियते? वीरस्य रसत्वं स्वीक्रियताम्। तर्हि यत्र प्रतिपाद्यते न चात्र वीरो रसः। यद्यपि प्रतीयमानः वीरः वर्तते रसः, किन्तु स वीरः रसः नास्ति। यतो हि उत्साहाश्रयः यः रामः वर्तते स रामः अंगरूपेण यत्र वर्णितः वर्तते दण्डकारण्यस्य उत्कर्षकरूपेण वर्णितः वर्तते। अतः रामस्य अंगता अस्ति। तन्निष्ठः यः उत्साहः वर्तते सोऽपि अंगम एव वर्तते। तो रसः यत्र रामस्य उत्कर्षं पोषयति, वीरत्वेन रामस्य उत्कर्षः। एवं उत्कृष्ट राम संबंधात् अत्र वर्णनीयस्य अरण्यस्य उत्कर्षः प्रतिपादितः भवति। तो तस्य इह अंगत्वात् एवं तस्य वीररसस्य रामद्वारा अंगता यत्र वर्तते। एवं भगवती रामे उत्साहः प्रतीयमानः, उत्साहाश्रयः रामः। अतः उत्साहः यदि न्यायमतं स्वीक्रियते तर्हि समवाय संबंधेन रामे वर्तते। एवं च रामस्य संयोग संबंधः अत्र दण्डकारण्येन प्रतिपादितः वर्तते। एवं रामनिष्ठः उत्साहायपि स्वाश्रय संयुक्तत्व संबंधेन स्वाश्रय संयोग संबंधेन दण्डकारण्यं प्रति अंगम भवति। एषा ध्वनिवादिनाम् आलंकारिकाणाम् एष सिद्धान्तः वर्तते यत् यत्र रसः अलङ्कार्यः भवति स एव प्रधानभूतः भवति। तस्मिन्नेव सहृदयस्य चित्तस्य विश्रान्तिः भवति। तदा रसस्य प्राधान्यं भवति। तत्रैव रसध्वनित्वं स्वीक्रियते। किन्तु यत्र रसादयः अंगानि भवन्ति, अन्यः कश्चन वाक्यार्थः पदार्थः वा प्रधानभूतः भवति, तत्र तु रसवदादि रूपः अलङ्कारः स्वीकृतः भवति प्राचीन सम्मतेन। तो रसवदलङ्कारात् एवं च रसात् परस्परं भेदः वर्तते। एतत् तत्र पूर्वम् अपि प्रतिपादितम् अस्ति, पंचमे उल्लासे प्रतिपादितं वर्तते। एवं रसस्य प्राधान्यात् नात्रालङ्कारतात् यः कौमारहरः स एव हि वरः इत्यादौ रसस्य तत्र प्राधान्यं स्वीकृतम्। अतः रसः तत्र अलङ्कारः नास्ति। शृङ्गाररसः स्वयमेव उपकार्यः वर्तते।
कस्यचन उपकारकः नास्ति। अतएव ध्वनिकृता उक्तं वर्तते प्रधानेऽन्यत्र वाक्यार्थे यत्रांगं तु रसादयः काव्ये तस्मिन्नलङ्कारो रसादिः इति मे मतिः। अतः रसस्य यत्र अलङ्कारत्वं स्वीकर्तुं शक्यते, रसवदलङ्कारः स्वीकर्तुं शक्यते, तो रसवदलङ्कारोऽपि भवति। वस्तुतः मम्मटमते रसवतः अलङ्कारत्वं नास्ति, गुणीभूतव्यङ्ग्यत्वं तत्र स्वीक्रियते। किन्तु प्राचां मतेन यदि रसवदलङ्कारः क्वचन स्वीकर्तव्यः तर्हि रसस्य अंगतायामेव स्वीकर्तव्यः इति प्रतिपादितं वर्तते। तत्तु विषयान्तरं वर्तते। किन्तु अत्र एतावदेव ज्ञातव्यं भवति यत् रसः यत्र अंगं वर्तते, अतः रसध्वनेः उदाहरणम् इदं पद्यं नास्ति, उदात्तालङ्कारस्य उदाहरणं भवति। अथवा प्राचां भामहादीनां मते रसवदलङ्कारस्य उदाहरणं भवितुम् अर्हति। एवं चित्रकाव्यमेव इदं वर्तते इति कथनस्य अभिप्रायः अस्ति। इत्थम् उदात्तनामकालङ्कारः द्विविधः। तर्हि परिष्कृतं लक्षणम् एवं भवति वर्ण्यमानः चमत्कारी समृद्धि योगः अथवा वर्ण्यमाना महापदार्थांगता उदात्तं वर्तते। समृद्धि योगः यत्र वर्ण्यते तत्रापि उदात्तालङ्कारः। एवं महापुरुषचरितस्य महापदार्थस्य उत्कृष्टस्य पदार्थस्य यत्र वर्णनीयं पदार्थं प्रति अंगता तत्रापि उदात्तालङ्कारः भवति। एवं अद्य उदात्तालङ्कार विषये यथामति प्रतिपादितम्।